नमो नमः। अग्रिमे पाठे चलामः। अचिष्णु धातु भ्रुवां युवोर्यङ्वङ्गौ इश्च उश्च इति यु तयोः युवोः ईवर्णो वर्णयोः इत्यर्थः। श्नुश्च धातुश्च भ्रूश्च इति द्वन्द्वः। प्रत्ययग्रहण परिभाषया श्नु प्रत्ययान्तं विवक्षितं युवोरिति धातोरेव विशेषणं। तदन्तविधिः श्नु भ्रुवोस्तु नित्यं उवर्णान्तत्वान् न तद्विशेषणं। ईवर्णान्तत्वं तु असंभवान् न तद्विशेषणं। संभवव्यभिचाराभ्यां स्याद् विशेषणमर्थवत् इति न्यायात्। अंगस्य इत्यधिकृतं ततश्च प्रत्यये परतः इति लभ्यते अचि इति तद्विशेषणं। तदादिविधौ सूत्रार्थो लभ्यते श्नु प्रत्ययान्तस्य ईवर्णो वर्णान्तस्य भ्रू इत्यस्य च इयङुवङ्गौस्तो अजादौ प्रत्यये परे गिच्च इत्यन्तादेशः। एरने काचो संयोगपूर्वस्य अत्र सूत्रे इणो यण इत्यतः यणि इत्यनुवर्तते। एरिति षष्ठ्यन्तम् ईवर्णस्य। पूर्वसूत्रे श्नु धातु भ्रुवाम् इति द्वन्द्वनिर्देशे अपि धातोरिति पृथक्कृत्य षष्ठ्यन्तम् अनुवर्तते, न तु भ्रुवौ अपि। तत्र ईवर्णाभावात् धातोरित्यनुवृत्तं च अवर्तते। एरिति धातोरिति षष्ठ्यन्तस्य विशेषणं तदादिविधौ सूत्रार्थो लभ्यते यत् धात्वव्यवसंयोगपूर्वो न भवति। यः ईवर्णस्तदन्तो यो धातुः तदन्तस्य अनेकाचोऽङ्गस्य यणजादौ प्रत्यये। उदाहरणानि यथा प्रध्यौ प्रध्यः प्रध्यं प्रध्यौ प्रध्यः प्रध्यि। शेषं पपीवत् रूपाणि भवन्ति। उदाहरणेषु सर्वप्रथमं प्रध्यौ इत्यस्य साधनं कुर्मः। प्रपूर्वकात् ध्यायतीति प्रधीः। अत्र ध्यायतेः सम्प्रसारणञ्च इति सूत्रेण क्विपि प्रत्यये। यकारस्य सम्प्रसारणम् इकारः, सम्प्रसारणाच्च इति सूत्रेण पूर्वरूपे, हलः इति सूत्रेण दीर्घे कृते, प्रधी इत्यत्र कृदन्तत्वात् कृत्तध्यतसमासाश्च इत्यनेन सूत्रेण प्रातिपदिकसंज्ञायां प्रथमायाः द्विवचने औ विभक्तौ प्रधी औ इति जाते। अचिष्णुधातु भ्रुवां युवोर्यङ्वङ्गौ इति सूत्रेण इयङादेशे प्राप्ते तं प्रवाद्य एरने काचो संयोगपूर्वस्य इत्यनेन सूत्रेण यणि कृते प्रध्यौ इति रूपं सिद्धम्। प्रधी इत्यत्र प्रध्यय प्रध्य इति शब्दस्य साधनम्। प्रधी इति कृदन्तत्वात् कृत्तध्यतसमासाश्च इत्यनेन सूत्रेण प्रातिपदिकसंज्ञायां प्रथमा बहुवचने जसि अनुबन्धलोपे प्रधी अस् इति जाते।
अचिष्णुधातु भ्रुवां युवोर्यङ्वङ्गौ इत्यनेन सूत्रेण इयङादेशे प्राप्ते तं प्रबाध्य एरने काचो संयोगपूर्वस्य इत्यनेन सूत्रेण यणि कृते सस्य रुत्वे विसर्गे प्रध्यः इति पदरूपं सिद्धम्। द्वितीय एकवचने प्रध्यम् प्रधि इति कृदन्तत्वात् कृत्तद्धितसमासाश्च इत्यनेन सूत्रेण प्रातिपदिकसंज्ञायां द्वितीयायाः एकवचने अम् विभक्तौ प्रधी अम् इति जाते अचिष्णुधातु भ्रुवां युवोर्यङ्वङ्गौ इत्यनेन सूत्रेण इयङादेशे प्राप्ते तं प्रबाध्य एरने काचो संयोगपूर्वस्य इत्यनेन सूत्रेण यणि कृते प्रध्यम् इति रूपं सिद्धम्। प्रध्यः प्रधि इति कृदन्तत्वात् कृत्तद्धितसमासाश्च इत्यनेन सूत्रेण प्रातिपदिकसंज्ञायां द्वितीयायाः बहुवचने षस् विभक्तौ अनुबन्धलोपे प्रधि अस् इति जाते अचिष्णुधातु भुवां युवोर्यङ्वङ्गौ इति सूत्रेण इयङादेशे प्राप्ते तं प्रबाध्य एरने काचो संयोगपूर्वस्य इत्यनेन सूत्रेण यणि कृते प्रध्यः इति रूपं सिद्धम्। प्रध्य प्रधि इति कृदन्तत्वात् कृत्तद्धितसमासाश्च इत्यनेन सूत्रेण प्रातिपदिकसंज्ञायां सप्तम्यां गी विभक्तौ प्रधि गी इति जाते अनुबन्धलोपे अर्थात् ङकारस्य इत्संज्ञायां तस्य लोपे प्रधि ई इति जाते अचिष्णुधातु भुवां युवोर्यङ्वङ्गौ इत्यनेन सूत्रेण इयङादेशे प्राप्ते तं प्रबाध्य एरने काचो संयोगपूर्वस्य इत्यनेन सूत्रेण यणि कृते प्रध्यि इति रूपं सिद्धम्। प्रधि इत्यस्य शेषानि रूपाणि पपिवत् साधनीयम्। अनेकाचः किम् एरनेकाचो संयोगपूर्वस्य इति सूत्रे शंका भवति यत् एरनेकाचो संयोगपूर्वस्य इति सूत्रे अनेकाचः इति पदपाठः किमर्थं कृतमस्ति। शंकायां सत्याम् अत्र उच्यते यत् अनेकाच्त्वात् अनेकाच्त्वाभावात् अर्थात् अनेकाच इति पदस्य पाठाभावात् न यणादेशः स्यादिति। यथा नि इति एकाचः अत्र नियौ इत्यत्र यणादेशाभावः इत्येव अस्य पदपाठस्य सार्थकत्वम्। यथा नीः नी इति क्विबन्तात् कृत्तद्धितसमासाश्च इत्यनेन सूत्रेण प्रातिपदिकसंज्ञायां प्रथमैकवचने सुविभक्तौ अनुबन्धलोपे सस्य रुत्वे विसर्गे नी इति रूपं सिद्धम्। नियौ नी इति क्विबन्तात् कृत्तद्धितसमासाश्च इत्यनेन सूत्रेण प्रातिपदिकसंज्ञायां प्रथमाद्विवचने औ विभक्तौ नी औ इति जाते अचिष्णुधातु भ्रुवां युवोर्यङ्वङ्गौ इत्यनेन सूत्रेण इयङादेशे कृते नियौ इति रूपं सिद्धम्। नियम् नी इति क्विबन्तात् शब्दात् कृत्तद्धितसमासाश्च इत्यनेन सूत्रेण प्रातिपदिकसंज्ञायां द्वितीयैकवचने अम् विभक्तौ अमि पूर्वः इति सूत्रेण पूर्वरूपे प्राप्ते तं प्रबाध्य परत्वात् अचिष्णुधातु भुवां युवोर्यङ्वङ्गौ
इत्यनेन सूत्रेण इयंगादेशे कृते नियम इति रूपं सिद्धम्। नियाम, नी इति क्विबन्तात् शब्दात् कृत् तद्धित समासाश्च इत्यनेन सूत्रेण प्रातिपदिक संज्ञायां सप्तम्यां गी विभक्तौ अनुबंधलोपे नी गी इति जाते अनुबंधलोपे नेराम नद्याम नीभ्य इति सूत्रेण आम आदेशे कृते अचिष्णु धातु भुवां युवोरियंगुवंगौ इत्यनेन सूत्रेण इयंगादेशे कृते नियाम इति रूपं सिद्धम्।